अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुख वार्ताः। पहलगाम इत्यत्र जातस्य आतङ्क्याक्रमणस्य अन्वीक्षणार्थं सर्वथा सज्जं विशेष सुरक्षाबलम्। सुरक्षाबलैः काश्मीरे इतोपि त्रयाणाम् आतङ्किनां गृहाणि विस्फोटेन ध्वस्तीकृतानि। पहलगामाक्रमणम् आलक्ष्य संयुक्तराज्यामेरिकीयस्य FBI इति अन्वीक्षणाभिकरणस्य भारतार्थं समर्थनम्। पाकिस्ताननागरिकाणां पारगमनपत्रस्य निरस्तीकरणनिर्णयस्य अद्य प्रभृति भवेत् अनुपालनम्। प्रधानमंत्री मोदी अद्य मन की बात इत्यनेन कार्यक्रममाध्यमेन स्वविचारान् समुपस्थापयेत्। मन की बात इति कार्यक्रमस्य 21+100तमः भागः भवेत् एषः। ऋतुविभागानुसारम् उत्तरभारते आगामि 4 दिनानि यावत् भवितुम् अर्हति उष्णवायोः प्रकोपः। तटीयक्षेत्रेषु च आर्द्रतायुतस्य औष्ण्यस्य प्रकाशिता संभावना। ईरान देशस्य सर्वतः बृहति नौबन्धनयोग्यखाते बन्दर अब्बास इत्यत्र जाते विस्फोटे मृतकानां संख्या 14 अभवत्। 700 जनाः तत्र अभवन् व्रणिताः। जम्मूकश्मीरस्य पहलगाम इत्यत्र जातस्य आतङ्क्याक्रमणस्य अन्वीक्षणं राष्ट्रियान्वेषणाभिकरणं कुर्यात्। सूत्राणाम् अनुसारेण अधुना अभिकरणमेतत् एतस्याः आतङ्क्याक्रमणघटनायाः औपचारिकम् अन्वीक्षणं कुर्यात्। इतः पूर्वं राष्ट्रियान्वेषणाभिकरणस्य दलेन घटनास्थलं निरीक्षितमासीत्। ज्ञातमेव यत् अस्य एव मासस्य 22 दिनाङ्के जम्मूकश्मीरस्य पहलगामस्थिते बैसरन् वनक्षेत्रे एतत् आक्रमणं जातमासीत्, यस्मिन् 26 जनाः मृताः आसन्, केचन च व्रणिताः आसन्। प्रधानमंत्री नरेंद्र मोदी दृश्यश्रव्यमाध्यमेन 51,000 नवनियुक्तेभ्यः युवभ्यः नियुक्तिपत्राणि वितीर्णवान्। एतत् हि वृत्तिमेलकानां 15 संस्करणमासीत्। देशे आहत्य 47 स्थानेषु वृत्तमेलकानाम् आयोजनं कृतं गतम्। 20-2000तमवर्षस्य अक्टोबर् मासतः वृत्तिमेलकानां समारम्भस्य पश्चात् केन्द्रप्रशासनेन 10 लक्षाधिकानि स्थायिवृत्तिः युवभ्यः प्रदत्ताः सन्ति। वृत्तिसृष्टये नियुक्तिषु च सर्वथा प्रामाणिकतां सुनिश्चेतुं केन्द्रप्रशासनस्य एषः विशिष्टः पदक्षेपः अस्ति। प्रधानमंत्री एतस्मिन् अवसरे देशस्य आर्थिकप्रगतिम् आन्तरिकसुरक्षां च दृढां कर्तुं युवशक्तिं विनिवेदितवान्। असौ उक्तवान् यत् दायित्वानां श्रद्धया परिश्रमेण च निर्वहणम् एव भव्यराष्ट्रस्य निर्माणं सुनिश्चितं करिष्यति। असौ नवनियुक्तानाम् आवाहनं कृतवान् यत् ते नागरिकदेवो भव इति मन्त्रं स्वजीवने अङ्गीकुर्युः इति। आपके कार्य का मकसद केवल पद प्राप्त करना नहीं है। आपका पद भारत के हर नागरिक की सेवा करने और देश की प्रगति में अपना योगदान देने के लिए है। अभी कुछ दिन पहले सिविल सर्विसेज डे पर मैंने एक मंत्र दिया था और मैंने कहा था कि हम सरकार में जितने भी लोग हैं, हमारे लिए तो एक ही मंत्र सर्वोपरि होना चाहिए और वो मंत्र है नागरिक देवो भव। नागरिक देवो भव। नागरिक की सेवा ही आपके लिए, हम सब के लिए देव पूजा के समान है। निर्मितिः डेटा इनोवेशन इत्येतानि विविधक्षेत्राणि सन्ति यत्र देशस्य युवानः स्वीयप्रतिभां विश्वस्य समक्षम् उपस्थापयन्तः सन्ति। भारतमधुना युवभ्यः प्रत्येकस्मिन् क्षेत्रे अवसरं कल्पते। प्रधानमंत्री
अत्रैव उक्तवान् यत् कतिपयानां दिवसानाम् अनन्तरमेव मुम्बैमहानगरे आयोक्ष्यमाणं वेव्स् इत्याख्यं सम्मेलनं कृत्रिमबुद्धिमत्ताक्षेत्रे किञ्च उदीयमानजनसञ्चारमाध्यमक्षेत्रे युवभ्यः एकं विशिष्टमञ्चं प्रदास्यति इति। मुंबई में वर्ल्ड ऑडियो विजुअल एंड एंटरटेनमेंट समिट यानी वेव्स 2025 का आयोजन होने जा रहा है। इस आयोजन के केंद्र में भी देश के युवा हैं। देश के यंग क्रिएटर्स को पहली बार इसी तरह का मंच मिल रहा है। मीडिया, गेमिंग और एंटरटेनमेंट फील्ड के इनोवेटर्स के लिए ये प्रतिभा दिखाने का अभूतपूर्व अवसर है। प्रधानमंत्री नरेंद्र मोदी अद्य प्रातः 11:15 मन की बात इति कार्यक्रमस्य माध्यमेन देशवासिभिः सह स्वविचारान् समुपस्थापयेत्। आकाशवाणी परस्य मासिककार्यक्रमस्य एतस्य अद्य 21+100तमः भागः प्रसारितः भवेत्। कार्यक्रमः एषः आकाशवाणी दूरदर्शनयोः समस्तकेन्द्रेभ्यः अन्तर्जालफलकेभ्यः दूरभाषानुप्रयोगाच्च प्रसारितः भवेत्। हिन्द्यां प्रसारणात् परम् एतस्य कार्यक्रमस्य क्षेत्रीयभाषासु अपि प्रसारणं यथासमयं जायेत। अवधेयं यत् कार्यक्रमः एषः प्रतिमासम् अन्तिमे रविवासरे प्रसार्यते। पहलगाम इत्यत्र जातस्य आतङ्क्याक्रमणस्य अनन्तरं भारतप्रशासनेन पाकिस्तानदेशीयानां नागरिकाणां प्रतिप्रेषणं समारब्धमस्ति। एतस्मिन् क्रमे उत्तरप्रदेशस्य आरक्षिविभागेन लखनऊनगरस्य गोमतीनगरे अस्थायी पारगमनपत्रवन्तः 8 पाकिस्ताननागरिकाः पाकिस्तानं प्रति प्रेषिताः सन्ति। आरक्षिपायुक्तः आशीष श्रीवास्तवः तावत् संसूचितवान् यत् आरक्षिविभागः सततं पाकिस्ताननागरिकान् चिह्नितान् कुर्वन् अस्ति, अथ तेभ्यः स्वदेशं प्रतिगन्तुं निर्देशः अपि विभागेन प्रदत्तः अस्ति इति। पहलगाम इत्यत्र आतङ्क्याक्रमणे नेपालदेशस्य नागरिकस्य सुदीप न्यौपाने इत्यस्य हत्यायाः विरोधे काठमाण्डु इत्यत्र विरोधप्रदर्शनम् आचरितं गतम्। नेपालदेशस्य नेशनल डेमोक्रेटिक पार्टी इति दलेन पाकिस्तानद्वारा आतङ्कवादस्य समर्थनस्य निन्दनं कृतम्, अथ पाकिस्तानार्थं विरोधप्रदर्शनपरा यात्रा अपि कृता। एतस्मिन् विरोधप्रदर्शने जनाः अतिमात्रं भागं निर्व्यूढवन्तः। सूत्राणाम् अनुसारेण प्रदर्शनकारिणः नेपालदेशे पाकिस्तानदूतावासे आतङ्क्याक्रमणस्य निन्दनं कुर्वन्तः एकं ज्ञापनपत्रं समर्पितवन्तः, अथ आवाहनं कृतवन्तः यत् पाकिस्तानदेशः आतङ्कवादं सर्वथा न समर्थयेत् इति। एप्रिल मासस्य 22 दिनाङ्के जम्मूकाश्मीरस्य पहलगाम इत्यत्र जातस्य आतङ्क्याक्रमणस्य संयुक्तराष्ट्रसुरक्षापरिषदा दृढतया निन्दनं कृतम्। संयुक्तराष्ट्रसुरक्षापरिषदा एतस्मिन् अवसरे उक्तं यत् आतङ्कवादः अन्ताराष्ट्रियशान्तिसुरक्षायाः कृते सर्वाधिकं गभीरं सङ्कटम् अस्ति। सुरक्षापरिषदः सदस्याः आतङ्कवादपरस्य अस्य निन्द्यकार्यस्य अपराधिनः आयोजकान्, वित्तपोषकान्, प्रायोजकान् च उत्तरदायिरूपेण न्यायालयसमक्षमानेतुं सबलं प्रतिपादितवन्तः। सुरक्षापरिषदा तत्रैव उक्तं यत् एतासां हत्यानाम् उत्तरदायित्वं येषाम् अस्ति ते अवश्यं कठोरतया प्रष्टव्याः। तथा च सर्वेभ्यः राज्येभ्यः आग्रहः कृतः यत् ते अन्ताराष्ट्रियविधीनां प्रासङ्गिकसुरक्षापरिषदः सङ्कल्पानां च अन्तर्गतम् एतस्मिन् विषये प्रासङ्गिकैः अधिकारिभिः सह सक्रियरूपेण कार्यं कुर्युः। राजपुरुषाः तत्र संयुक्तराष्ट्रस्य नियमावल्याः अनुसारम् अन्ताराष्ट्रियविध्यनुसारं च आतङ्कवादम् अन्ताराष्ट्रियशान्तिसुरक्षायाः कृते सङ्कटत्वेन वर्णितवन्तः। संयुक्तराष्ट्रप्रवक्ता स्टीफन दुजारिक इत्यनेन उक्तं यत् संयुक्तराष्ट्रं क्षेत्रस्थितिं सततं निरीक्षते। असौ भारत-पाकिस्तानदेशयोः प्रशासने आलक्ष्य अधिकाधिकं धैर्यार्थम् आग्रहं कृतवान्।
असमराज्यस्य मुख्यमंत्री हिमंत बिस्वा शर्मा अथ असमराज्यस्य भाजपाध्यक्षः दिलीप सैकिया इत्यसौ राज्ये आगामि पञ्चायत निर्वाचनेभ्यः असमराज्यार्थं भाजपेति दलस्य नैर्वाचनिकं घोषणापत्रं प्रकाशितवन्तौ। घोषणापत्रमेतत् राज्ये ग्रामीणसमुदायानां भविष्यार्थं तेषां विकासाय प्रगतये च व्यापकमार्गदर्शिकां प्रदद्यात् इति। ऐषमः कैलासमानसरोवरयात्रा जून मासतः ऑगस्ट मासपर्यन्तं भविष्यति। ऐषमः पञ्चवर्गाः उत्तराखण्डराज्यस्य लिपुलेख इत्येतत् अथ 10 वर्गाः सिक्किमराज्यस्य नाथुला इत्येतत् सीमस्थलम् अतिक्राम्य पवित्रयात्रां करिष्यन्ति। प्रत्येकस्मिन् वर्गे 50 यात्रिणः भविष्यन्ति। यात्रार्थं पञ्जीकरणं कारयितुं kmy.gov.in इत्येतत् जालपुटम् उद्घाटितमस्ति। विदेशमन्त्रालयेन सूचितं यत् आवेदकेषु यात्रीणां चयनं निष्पक्षं सङ्गणकनिर्मितया महिला-पुरुष-सन्तुलनप्रक्रियया करिष्यते। एषा प्रक्रिया पूर्णरूपेण प्रामाणिकी अथ आङ्किकीया अस्ति। ऋतुविभागेन आगामि 4 दिनानि यावत् राजस्थान, मध्यप्रदेश, हरियाणा, पञ्जाब इत्येतेषु राज्येषु उष्णलहर्याः प्रकोपस्य अनुमानं प्रकाशितमस्ति। बिहार, झारखण्ड, केरल, तमिलनाडु, पुदुच्चेरी इत्येतानि स्थानानि समेत्य तटवर्तिनि आन्ध्रप्रदेशे आर्द्रतायुतस्य औष्ण्यस्य अपि अस्ति अनुमानम्। पञ्जाब, हरियाणा, चण्डीगढ़, दिल्ली, राजस्थान इत्येतेषु स्थानेषु च आगामि दिनद्वयं यावत् तापमानं यथावत् उष्णतायुतं भवेत् इति अनुमीयते। प्रियाः वार्तावलीवीक्षकाः, जानन्ति एव भवन्तः यत् अद्य रविवासरावसरे वार्तावल्याः अभिनवाङ्कस्य पुनः प्रसारणं प्रातः 7:30 जायेत। तावत् पश्यन्तु नाट्यशास्त्रसमाधृतम् एतदङ्कसम्बद्धमेव लघुप्रचारचलच्चित्रम्। न तत् ज्ञानं न तत् शिल्पं न सा कला न सा विद्या. So I think there is nothing which is not connected to Natyam. वशमज्ञाति तस्मै सत्यात्मने नमः। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।